सच्चिदानंद रूपाय विश्वत्पत्यादि हेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः। श्रीकृष्णाय वयं नमः। सच्चिदानंद घनस्वरूपं परमात्मानं वारं वारं प्रणम्य साप्ताहिक विषयत्वेन उद्घोषितो यः विषयः संघे शक्तिः कलौ युगे, एनं विषयं अवलंब्य किंचित् वक्तुम् इच्छा विवक्षा वर्तते। तथा तु सर्वप्रथमः प्रश्नः यत् संघः नाम किम्। संघः इत्युक्ते सति संघतिः, संगठनं वा। संघे शक्तिः, एतदपि वयं जानीमः, शक्तिं विना, शक्तिं विहाय कदापि कश्चनोपि किमपि कार्यं सम्पादयितुं न शक्नोति। बलं नास्ति तर्हि किमपि नास्ति। अस्माकं साप्ताहिकविषयत्वेन उद्घोषितः पूर्वविषयः शरीरमाद्यं खलु धर्मसाधनं, धर्मसाधनं शरीरं, सबलं शरीरम्। अतः शक्तिः न तदा किमपि न, किन्तु विशेषतः कलौ शक्तिविषये संघे शक्तिः, संघः एकसूत्रता, संघतिः संगठनं, सविशेषतः कार्यसाधकम्। अत्र शङ्का एव नास्ति। एतस्याः शुक्तेः उदाहरणार्थमेव हितोपदेशे एका कथा समायाति। यदेकस्मिन् वने व्याधेन पक्षिमारणाय भूमौ तण्डुलकणान् विकीर्य जालं विस्तीर्णं, स्वयं च व्याधः प्रच्छन्नः भूत्वा स्थितः। तस्मिन्नेव समये चित्रग्रीवो नाम कबोतराजस्य परिवारः वियति विसर्पः तण्डुलान् अवलोकयामास। सर्वे च कपोताः तत्रागताः यथैव तण्डुलान् भक्षयितुं प्रवृत्ताः तथैव जालेन बद्धाः बभूवुः। किन्तु चित्रग्रीवः सङ्गशक्तिप्रभावं जानाति स्म, अतः तेन उक्तम् अस्माभिः सर्वैः एकचित्तीभूय जालमादायोड्डीयताम्। यतोहि संघे शक्तिः, यतोहि अस्माद् यदि अस्माभिः स्वीयमात्मानं रक्षणीयं चेत् तदा एकसूत्रतायाः एव प्रभावः, संघस्य एव प्रभावः, संघशक्तिः प्रदर्शनीया भविष्यति। यतोहि तुच्छैः अपि यदि संघः क्रियते चेत्, संघबलं प्रदर्श्यते चेत् तदा स्वाभाविकतया तेषाम् एव विजयः भवति।
तत्र चित्रग्रीवः कपोतराजः उक्तवान् आसीत् अल्पानामपि वस्तूनां संहतिः कार्यसाधिका संहतिः कार्यसाधिका तृणिर्गुणत्वमापन्नैर् बाध्यन्ते मददन्तिनः अथवा बाध्यन्ते मत्तदन्तिनः अत्र स्वाभाविकतया सरलः अर्थः यदि विचार्यते चेत् संहतिः कार्यसाधिका यदि निर्बलाः अपि एकत्रीभूताः भवन्ति तदा निर्बलानामपि सङ्घः भवति तस्मिन् सङ्घे शक्तिर्भवति यतोहि शक्तिं विना किमपि साधयितुं न शक्नुमः यथा पिपीलिकाः सर्वाः एकत्रीभूताः तं सर्पमपि नीत्वा गन्तुं शक्नुयुः शक्नुवन्ति वा अत्रापि उदाहरणं दत्तं तृणिर्गुणत्वमापन्नैः यदा तृणान्यपि एकत्रीभूतानि भवन्ति तृणान्यपि सङ्गीभूतानि भवन्ति तदा सबलं रज्जुः तेन हस्तिनः अपि बध्यन्ते अनेन प्रकारेण सङ्गबलमहत्त्वं सङ्गशक्तिस्वरूपं सङ्घस्य महत्त्वं तथा प्रतिपादितं चित्रग्रीवेण तेन कारणेन एतत् श्रुत्वा पक्षिणः सर्वे जालमादायोत्पतिताः चित्रग्रीवस्य मित्रेण एकेन मुषकेन सर्वेषां बन्धनानि छिन्नानि एतदुदाहरणं शङ्घे शक्तिः कलौ युगे एतत् उदाहरणम् अस्मान् सर्वान् सूचयति अस्माभिः सङ्घशक्त्या एव कार्यं सम्पादनीयं सङ्घः इत्युक्ते पुनः कथयामि सङ्घटनं करणीयं तत्र सङ्घटनं यदि वयं कुर्मः तदा कार्यं सरलतया सहजतया सुगमतया सम्पादयितुं वयं शक्नुमः एकाकिनः जनस्य बलं तथा न प्रभवति यथा सङ्घटितसमाजस्य सङ्घटितजनानां बलं प्रभवति सङ्घटिताः तन्तवः सुदृढरज्जुरूपं प्राप्य गजमपि बद्धुं शक्नोति इति अथवा तन्तवः शक्नुवन्ति इति अतः यथाशक्यं चेत् अस्माभिः सर्वैः अपि समाजगतं सामाजिकं सङ्घटनम् अवश्यमेव सदा सर्वदा देशस्य हितं विचिन्त्य आचरणीयं तेन एव सङ्घे शक्तिः अतः वयं सर्वप्रकारकं मातृभूमेः क्षेम समाजस्य उत्कर्षः स्वकीयञ्च कल्याणं साधयितुं शक्नुमः पारस्परिको सदा सर्वदा सद्व्यवहारः तदर्थम् उदात्तचरितं तदर्थं सदा सर्वदा मनः प्रसन्नं तथा च सहनशीलता एतदपि अत्र परमावश्यकं यतोहि मानवेन सङ्घटने शक्तिः प्रदर्शनीया चेत् तदा पारस्परिकसद्व्यवहारः अपि सम्पादनीयः तदर्थम् अस्माभिः सदा सर्वदा चिन्तनीयं किन्तु
सारस्तु अयमेव यत् कलौ सङ्घे शक्तिः अस्तु नमामि विरमामि च।